यदारा बहुधा दोहमानं शरणन्नो लोकेषु विधां ददातु तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयः दिवीव चक्षुरादतं तद्विप्रासो विमन्यवो विष्णोर्यः परमं पदं पर्याप्याहनन्तरायाय सर्वस्तोमोतिरात्रमुत्तममहद्भवति सर्वस्य सिद्ध्यै सर्वमेव तेनाप्नोति सर्वं जयति सप्रसपां मे गोपाय ये च शब्द्याः सपासतः तानिन्द्रियावतः कुरु सर्वमायुरुपासताम् अहे पत्नी अमन्त्रं मे गोपाय यं ऋषयस्त्रैर्विदा विदुः ऋचः सामानि यजुहुंषि साहिश्रीरमृता सदा भद्रं कर्मेभिः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः